सम्यक्। तर्हि कृष्ण भवानेव प्रथमश्लोकं वदति वा? पठामि संस्कृतं नित्यं। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् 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 वन्दे संस्कृतमातरम्। सम्यक्। तत्र द्वितीयं श्लोकं विमला भगिनी भवती वदति वा? आं महोदय। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। दिनेश महोदय तृतीयं श्लोकम्। आम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सम्यक्। जयश्री भगिनी तत्र चतुर्थं श्लोकम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। सम्यक्। तर्हि इदानीं किं कुर्मः वयं इदानीम् अत्र कैलिफोर्निया मध्ये 8:06 6:08 अस्ति। वयं 5 निमिषान् यावत् समयं स्वीकृत्य एतावत् पर्यन्तं तत्र चतुर्थस्तरीय शिबिर पाठ्यबिन्दवः इत्युक्ते मुख्यांशान् चतुर्थस्तरे अस्माभिः ज्ञातव्याः अंशाः तान् अंशान् वयं पठितवन्तः। पवन महोदयः प्रायः आरम्भे किञ्चित् पाठितवान्, अहम् अनुवर्तनं कृतवान्। गतसप्ताहपर्यन्तं वयं मन्दमन्दमेव पठितवन्तः। सामान्यतया तत्र अभिमुख शिबिरं भवति चेत् तर्हि 10 घण्टात्मकं शिबिरं प्रतिदिनं घण्टाद्वयं वा अथवा वीकेण्ड् भवति चेत् प्रायः 5-6 घण्टाः प्रतिदिनं तथा दिनद्वयं वा अथवा कदाचित् घण्टात्रयं प्रतिदिनं तथा कृत्वा आहत्य 4 दिनानि साटर्डे सण्डे तथा किमपि तादृशं किमपि वयं पाठयामः सामान्यतया अभिमुखवर्गेषु। परन्तु अभिमुखवर्गेषु अपि भवन्तः जानन्ति तत्र अभ्यासः किञ्चित् शीघ्रमेव भवति। किमर्थमित्युक्ते सर्वे एकत्र भवन्ति। अहं पृच्छामि चेत् भवन्तः अवगच्छन्ति तत्र। परन्तु अत्र तु आन्लैन् माध्यमेन इति कृत्वा किञ्चित् मन्दमेव अभवत्। भवतु नाम इदानीं 5 निमिषान् यावत् समयं स्वीकृत्य भवन्तः वयं यत्तत् पठितवन्तः तस्य किञ्चित् परिशीलनं कुर्वन्तु। कृत्वा अत्र किं मम मार्जालः आगतः बिल्लु, सः अपि पठितुम् इच्छति। सो तर्हि तत्र तान् अंशान् परिशील्य अस्तु एतस्मिन् विषये अहम् अवगतवान् अथवा अत्र मम प्रश्नः अस्ति अथवा सन्देहः अस्ति अथवा एवं भवितुम् अर्हति वा तत्र कामेण्ट् रूपेण किमपि अहं चिन्तयामि भवन्तः सत्यं केचन सर्वे सर्वान् वर्गान् आगन्तुं न शक्तवन्तः इत्युक्ते कदाचित् पर्वदिनम् इति कृत्वा वा अथवा अन्यत् किमपि कार्यम् आपतितम् इति वा भवन्तः न आगतवन्तः। अधुनापि अहं वदामि किल तत्र अस्माकं वाट्साप् गणे 50 अधिकजनाः सन्ति। परन्तु अत्र वर्गे तु भवन्तः 14 जनाः एव सन्ति। तत्र कृष्णमहोदयस्य पुत्रमपि गणयामश्चेत् 15 जनाः भवन्ति। तर्हि भवतु नाम वयं केवलम् अश्वाय जलं कुत्र अस्ति इति दर्शयितुं शक्नुमः, परन्तु जलपानं तु अश्वस्य वयं किमपि कर्तुं न शक्नुमः। तर्हि भवन्तः 5 निमिषान् यावत् स्वीकृत्य किञ्चित् परिशीलयन्तु। अनन्तरं पुनः अहम् अत्र भवामि। अनन्तरं ततः वयं किञ्चित् परिशीलनं कृत्वा वयम् अग्रे सरामः। अद्य आरभ्य तत्र अस्माकं पाठ्यपुस्तकं यदस्ति
गीतासोपानं द्वितीयभागः इति। द्वितीयभागः। हा, मम समीपे तत् पुस्तकमस्ति, परन्तु अधुना प्राप्तुं न शक्नोमि। परन्तु मम समीपे भाषाप्रवेश द्वितीयभागः अस्ति। पाठाः तु समानाः एव, पाठ्यांशाः। केवलम् अत्र तत्र कदाचित् गीतासोपानमिति कृत्वा गीतातः स्वीकृतानि उदाहरणानि वा सूक्तयः वा तत्र भवन्ति। चिन्ता नास्ति, वयं पठामः। अस्तु वा? 5 minutes फ्रॉम नाउ भवन्तः मा कुत्रापि मा गच्छन्तु, परिशीलनं कुर्वन्तु। परिशीलनं कृतवन्तः इति मन्ये। तर्हि कोऽपि प्रश्नः अस्ति वा कस्यापि? आम्, न जानामि। प्रश्नः अस्ति, परन्तु कथं पृच्छामि इति न जानामि, अथवा सङ्कोचः अस्ति, तथापि भवितुमर्हति। अस्तु, तर्हि भवतां प्रश्नः न सन्ति इति मन्ये। तर्हि वयम् अग्रे सरामः। तत्र अस्माकं पाठ्यांशेषु अंशत्रयं वयं तत्र इत्युक्ते तस्मिन् विषये चर्चां न कृतवन्तः। तद् वयम् आरम्भे चर्चां कृत्वा वयम् अग्रे सरामः। तत्र एकं प्रथमं तु शेर् करणीयमस्ति। तर्हि द्रष्टुं शक्नुवन्ति वा? आम्। अस्तु, तर्हि हितेश, भवान् पठतु। पुस्तक तत्र पुस्तकानां परिचयः, भाषाप्रवेश। एकक्षणम्। इदानीं सर्वे प्रायः सर्वं द्रष्टुं शक्नुवन्ति। अस्तु, पुस्तकानां परिचयः, भाषाप्रवेशः द्वितीयभागः, गीतासोपानं द्वितीयभागः, सम्भाषणसोपानं, शब्दकोशः, आप्टेकोशः, रूपचन्द्रिका इति तत्र कानिचन पुस्तकानि। एतानि पुस्तकानि भवतां समीपे सन्ति वा? सर्वेषां समीपे? सर्वे न सन्ति। शब्दकोश रूपचन्द्रिका नास्ति मम समीपे। किं नास्ति? शब्दकोशः रूपचन्द्रिका। शब्दकोशं भवन्तः क्रीणन्तु। मीन् सत्यम्, आन्लैन् माध्यमेन अपि प्राप्तुं शक्नुमः आप्टेकोशं, परन्तु यथा अहं वदामि, हार्ड् कापी अस्ति चेत् एकरीत्या एकवारं उत्तमं भवति, सुलभं भवति। सो हार्ड् कापी अपि क्रीणन्तु, अस्माकं पुस्तकापणे लभ्यते। सम्भाषणसोपानम् इति अपरं पुस्तकं, लघुपुस्तकं। तत्र सम्भाषणनिमित्तं तद् बहु आवश्यकं भवति, तदपि क्रीणन्तु। तर्हि पूर्वं यानि पुस्तकानि भवन्तः क्रीतवन्तः तानि पुस्तकानि, इत्युक्ते अभ्यासपुस्तकं, कालबोधिनी, सुगन्धः, अभ्यासदर्शिनी, भक्तिवल्लरी, भाषाप्रवेशः प्रथमभागः, पञ्चतन्त्रकथाः, सुगन्धः इत्यादीनि पुस्तकानि यानि भवन्तः पूर्वं प्रथमस्तरस्य कृते, द्वितीयस्तरस्य कृते, तृतीयस्तरस्य कृते च तत्र पठितुं भवन्तः क्रीतवन्तः, तानि पुस्तकानि अपि भवन्तु। तैः सह एतानि नूतनानि पुस्तकानि, भाषाप्रवेशः प्रथम द्वितीयभागः अथवा गीतासोपानस्य द्वितीयभागः। अत्र तु पवन महोदयः गीतासोपानं स्वीकृत्य एव पाठयति, तदर्थमेव तद् पुस्तकम् अपेक्षितं। रेफरेन्स् रूपेण भवन्तः भाषाप्रवेशपुस्तकमपि क्रेतुं शक्नुवन्ति। तदनन्तरं सम्भाषणसोपानम् इति पुस्तकं, तदनन्तरं तत्र आप्तेकोशः, अनन्तरं किं भगिनि?
रूपचन्द्रिका पुस्तकम् इति। हा तत् वदामि तदेव आप्टेकोशः रूपचन्द्रिका च। सो एतानि पुस्तकानि भवन्तः क्रीणन्तु। रूपचन्द्रिका इत्युक्ते कदाचित् रूपचन्द्रिका कार्यालये इत्युक्ते अस्माकं पुस्तकापणे न लभ्येत। मीन् सर्वदा न लभ्यते इत्यपि नास्ति। भवन्तः पश्यन्तु तद् नास्ति चेत् अन्यः कोऽपि धातुकोशः यथा अहम् उक्तवान् बृहत् धातुकुसुमाकरः बृहत् शब्दकुसुमाकरः तथा पुस्तकं क्रेतुं शक्नोति। सो तत् क्रीणन्तु। इदानीं तु भवतां सर्वेषां हस्ते गीतासोपानस्य द्वितीयभागस्य पुस्तकम् अस्ति किम्? आम् महोदय। आम् आम् पुरतः अस्ति समीपे? मम समीपे नास्ति। सम्यक् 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 उत्तमं। तथैव अन्यानि पुस्तकानि अपि क्रीणन्तु तत्र। सो यथा भवन्तः अत्र पुस्तके तत्र अनुक्रमणिका इति भवति किल। अनुक्रमणिका नाम के पाठाः पुटसङ्ख्या का इत्यादिकं पाठ्यस्य मुख्यविषयः कः इति तत्र अनुक्रमणिकायां दीयते। तत्र भाषाप्रवेशपुस्तकं मम समीपे अस्ति, परन्तु तत्र कदाचित् पाठस्य शीर्षकं भिन्नं भवति। शीर्षकं नाम टैटल् अत्र किञ्चित् भिन्नं भवति, तत्र किञ्चित् भिन्नं भवति। सो तत्र सप्तमः पाठः कः चक्रमहोदय? सप्तमः पाठः जहि शत्रुं महाबाहो। जहि शत्रु महाबाहो इति तत्र अस्ति। अत्र भाषाप्रवेशे तु धूर्तसंहारः इति अस्ति। गीतासोपाने तु तत्र किं भवति इत्युक्ते तदा कदाचित् वयं वदामः किल यत् वक्तव्यं तदेव किञ्चित् पोलिटिकलि करेक्ट् वदामः इति, तथा अस्ति। अत्र तु डैरेक्ट्लि अस्ति धूर्तसंहारः इति। शिवाजी महाराजः सः धूर्तः आसीत् किल, अफजल् खान् तं धूर्तं संहृतवान्। सो भाषाप्रवेशे तु यथावत् अस्ति, यथा वयं सर्वे वदामः। गीताप्रवेशे तु गीतासोपानपुस्तके तु पोलिटिकलि करेक्ट् रूपेण गीतातः स्वीकृत काचित् सूक्तिः तत्र दीयते शीर्षकरूपेण। अत्र तु धूर्तसंहारः इत्येव अस्ति। सः एव तत्र धूर्तसंहारः अफजल् खानस्य। तत्र विशेषणविशेष्यभावः इति भवति। तो अहं पूर्वमपि उक्तवान् विशेषणविशेष्यभावः तत्र अवधानं दातव्यं। सम्भाषणावसरे अथवा लेखनावसरे बहु मुख्यं भवति। अहम् उक्तवान् कानिचन उदाहरणानि दत्तवान् अपि पूर्वम्। अधुना अपि अनेके कार्यकर्तारः यदा वदन्ति अथवा लिखन्ति अस्य वर्षे अथवा अस्मिन् वर्षस्य इति लिखन्ति। तत्र गतम् अस्य वर्षस्य इति तत्र स्थानद्वये अपि षष्ठी विभक्तिः अपेक्षिता, अथवा अस्मिन् वर्षे इति सप्तमी विभक्ति वा। परन्तु कॉम्बिनेशन देयर ऑफ न चलति। अस्मिन् वर्षे अथवा अस्य वर्षस्य, अस्य वर्षे अथवा अस्मिन् वर्षस्य न, तद् गतम्। तो तदेव तादृश विशेषणविशेष्यभावः इति। सो तद् वयम् इदानीं पठामः, अस्तु वा? तत्पूर्वम् इतोपि तत्र अंशद्वयमस्ति। अंशद्वयं किमिति पश्यामः। वसन्त भवान् पठति वा? द्वितीयबिन्दुः तत्र सम्भाषणसन्देशः। सम्भाषणसन्देशस्य ग्राहकत्वम् अस्मिन् स्तरे सर्वेः अनिवार्यं। भाषावर्गे पत्रिकायां मुद्रितानां कथानां पठनम्। पुनः पठतु।
संभाषण संदेशस्य ग्राहकत्वम् अस्मिन् स्तरे सर्वे हाँ पुनः पठतु। अस्मिन् स्तरे सर्वे एक क्षणम् सर्वे एक क्षणं न अन्य अन्य कोऽपि साहाय्यं मा करोतु, सः एव चिन्तयतु। इदानीं पठतु। अस्मिन् स्तरे सर्वैः अनिवार्यं पुनः पठतु। अनिवार्यं पुनः पठतु। अनिवार्यं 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 भाषावर्गे पत्रिकायां मुद्रितानां कथानां पठनम्। अस्तु सम्यक्। तर्हि इदानीम् एकैकः आम् न इति वदन्तु। सम्यक् एकक्षणं सो एकैकः वदतु आम् न। सन्देशस्य ग्राहकत्वम् अस्ति नास्ति। सारणीकर् ऑनलाइन अस्ति। चिन्ता नास्ति। ज्योति भगिनी अस्ति अस्ति न तु आसीत् अथवा भविष्यति। अस्ति नास्ति। आसीत् न आसीत् इति न पृच्छामि, भविष्यति न भविष्यति न पृच्छामि, वर्तमानकाले। अस्तु शैलश्री भगिनी। अहं प्रश्नं न जानामि, ज्ञातुं न सम्भाषण सन्देशः इति जानाति वा? आमामां तस्य ग्राहकत्वम् अस्ति वा? अस्ति अस्ति महोदय। अस्ति। हितेश? आम् अस्ति। चक्र? नास्ति। देवशीष? आं महोदय अस्ति। वसंत? आसीत् अद्य नास्ति। न पुनः वदामि। अस्ति नास्ति। नास्ति अस्ति वा? नास्ति नास्ति। जयश्री भगिनी? नास्ति। दिनेश? नास्ति। विमला भगिनी? नास्ति महोदय। विद्या भगिनी? विद्या भगिनी? अस्ति। अस्ति। माया भगिनी? अस्ति महोदय। कृष्ण? अस्तु महोदय। अस्ति अस्ति। कुन् वद? अस्ति। अस्ति। सो इदानीं ये नास्ति इति उक्तवन्तः किल, सो भवतां कृते यु हैव गॉट एक्साक्टली 12 hours। इदानीं तु अत्र 6:30। by 6:30 California time you need to have the subscription done. Okay, कथं कुर्वन्ति? ऑनलाइन करणीयं तावदेव, बहु सुलभं करणीयम्। अस्तु वा? सो चक्र अनन्तरम् अन्य पञ्चशाः न उक्तवन्तः किल, नास्ति नास्ति इति। वसन्तः, दिनेशः, विमला भगिनी इत्यादयः। सो भवन्तः सर्वे। So I need a response from you that you have got the subscription by 6:30 a.m. tomorrow. So 12 hours from now. अस्तु वा? कृपया लिखन्तु। अद्य कः वासरः? बुधवासरः। Thursday, November 30th, 6:30 a.m. Pacific time. I will have Sandesha subscription. संस्कृतं लिखन्तु, आङ्ग्लभाषा उक्तवान् अहम्। अस्तु। एलिमेण्टरी स्कूल मध्ये बालानां कृते होम्वर्क् दीयते, तदा तु यदि होम्वर्क् न क्रियते चिन्ता नास्ति, शिक्षकः वदति अस्तु श्वः करोतु। यदा सः बालकः मिडल स्कूल आगच्छति तदा वदति भवान् न करोति चेत् गृहं शालां मा आगच्छतु, गृहं गच्छतु, कृत्वा आगच्छतु इति वदति। तथा भवन्तः चतुर्थे स्तरे सन्ति, अत्र तु आग्रहः क्रियते एव, by force you have to do it, otherwise there is no point। तत्र किमर्थं गोविन्दः एवं वदति इति मा चिन्तयन्तु। भवद्भिः
तत्र केचन नियमाः भवन्ति, ते पालनीयाः, तदर्थमेव। So by tomorrow morning I want all of you to have subscription. अस्तु वा? अस्तु। इदानीं किं कः प्रश्नः? अस्ति। द्वितीयप्रश्नः, सन्देशग्राहकत्वम् अस्ति। अस्मिन् मासे अहम् उद्घाटितवान्, दृष्टवान्, पठितवान्, किमपि न्यूनातिन्यूनम् आन्लैन् अस्ति चेत् आन्लैन् उद्घाटितवान्, हार्ड् कापी अस्ति चेत् तत्र अनुलप्तः स्वीकृत्य ओपन् कृत्वा उद्घाटितवान् इति। पठनं न पृच्छामि, केवलम् उद्घाटनमिति वदामि। सारणीकर्म महोदय कृतवान् अस्मिन् सप्ताहे, अस्मिन् मासे, न तु सप्ताहे। ऐ एम् टाकिङ्ग् अबौट् द मन्त् ऑफ नवंबर। ना सारणीकर जी? आम् कृतवान्? न न न कृतवान्। ज्योति भगिनी अस्ति किल भवत्याः? आम् आम् महोदय। भवती उद्घाटितवती वा? आम् आम्। शैलश्री भगिनी उद्घाटयामि। उद्घाटितवती अथवा न? आम् उद्घाटितवती। हितेश? आम् महोदय। अस्तु, चक्रस्य नास्ति। देवशीष? आम् महोदय। वसन्तस्य नास्ति। जयश्री भगिन्याः अस्ति वा? नास्ति। नास्ति। दिनेशस्य अपि नास्ति। विमला भगिनी अपि नास्ति। विद्या भगिनी अस्ति। विद्या भगिनी भवति? डोंट रिमेम्बर, न स्मरणीय, न स्मरामि। इत्युक्ते भवती उद्घाटितवती न इति न स्मरति एव। न स्मरति। अस्तु। न स्मरति। माया भगिनी? न उद्घाटितवती। कृष्ण महोदय? न। कुन्वरा? आम् महोदय, उद्घाटितवान्। सम्यक्, उत्तमम्। सो भवन्तः गृहे तत्र कदाचित् कदलीफलं खादितुम् इच्छन्ति, कदलीफलं स्वीकुर्वन्ति, ततः त्वक् तत्र एवं कुर्वन्ति, अनन्तरं किं कुर्वन्ति? खादन्ति वा न वा? इदानीं खादितुम् इच्छन्ति, तत्र कुत्रचित् पाकशालायां वा अन्यत्र वा कदलीफलानि सन्ति गृहे, एकं स्वीकुर्वन्ति, अनन्तरं यदा स्वीकुर्वन्ति किं कुर्वन्ति? एवमेव हस्ते गृहीत्वा ध्यानं कुर्वन्ति वा? एवं तत्र त्वचः निर्मूलं भवति किल, इत्युक्ते तद् निष्कासयन्ति। अनन्तरं किं कुर्वन्ति? तदनन्तरं पुनः ध्यानं कुर्वन्ति वा न? खादन्ति एवं वा अथवा किमपि कृत्वा, अथवा मिल्क् शेक् वा किमपि कृत्वा खादन्ति किल भवन्तः। तथा अत्रापि सम्भाषणसन्देशस्य ग्राहकत्वम् अस्ति, गृहं प्रति आगतम् अथवा आन्लैन् माध्यमेन अस्ति, न उद्घाटयामश्चेत् कथं करणीयम्? अस्तु वा? कदाचित् प्रतिदिनं कुर्वन्तु इति न वदामि, मासे एकवारं तत्र बालमोहिनी कथाः सन्ति इत्यादिकं, तद् तदेव अनिवार्यम् इति। तत्र वसन्तमहोदयः पठितवान् किल, अनिवार्यम् तदेव अनिवार्यम्। तत्र अनिवार्यं तत्र किं, तत्र कीदृशं पदम् अनिवार्यम् इति? अव्ययम्। अनिवार्यम् अव्ययं, सत्यम्। अन्य कोऽपि वक्तुम् इष्टवान्, किमपि वक्तुम् इष्टवान्? किम् अनिवार्यम् इति कीदृशं पदम्? अव्ययम् इति सम्यक् इति वसन्त महोदय वदति। नामपदं सत्यं। तत्र विशेषणं कृदन्तरूपम् अस्ति। सो अनिवार्या, अनिवार्यः, अनिवार्यम् इति तत्र तेषु लिङ्गेषु अपि विशेषणत्वेन तद् भवति।
हा तत्र किम् अस्ति निवारणम् इति अस्ति किल निवारणम् इति वारणं निवारणं वारणं नाम एतत् उदाहरणम् एतत् पुस्तकमस्ति अत्र एतदस्ति एतत् एतद् भवति वारणम् अस्तु वा एतद् निवारणं निष्कासयामः अनिवार्यं नाम करणीयमेव इति कंडीशनल वा तो संभाषण संदेशस्य ग्राहकत्वं स्वीकृत्य तस्य पठनम् अपि अपेक्षितम् सप्ताहे एकवारम् इति वक्तुम् इच्छामि परन्तु अत्रत्य भवतां स्थितिं दृष्ट्वा मासे एकवारम् इति इदानीं वदामि तत्र मासे एकवारं भवद्भिः पठनीयम् न्यूनातिन्यूनं तत्र बालमोदिनी कथाः भवन्ति किल तत्र प्रायः 3 कथाः भवन्ति प्रतिमासं तेषु कथासु भवन्तः तत्र न्यूनातिन्यूनं एकां वा कथां पठन्तु अस्तु वा आम् कर्तुं शक्नुवन्ति तदवश्यकम् अस्तु सो तर्हि प्रथम अंशः आसीत् पुस्तकानि इति तत्र सो भवन्तः तानि पुस्तकानि क्रीणन्तु किं तद् सम्भाषणसोपानम् अनन्तरं इदानीं ग्राहकत्वं सन्देशस्य अनन्तरं गीताशोभन प्रथम द्वितीयभागस्य पुस्तकं तु अस्ति एव भवतां समीपे सो एतानि पुस्तकानि क्रीणन्तु तदेकम् अनन्तरं सम्भाषणस्य ग्राहकत्वं द्वितीय अंशः आसीत् अनन्तरं तृतीय अंशः कः इति पश्यामः हा तत्र ज्योति भगिनी भवती पठति वा संस्कृत भारत्याः अहं ज्योति भगिनी पठतु दीप्ति संस्कृतभारत्याः कार्ये सहयोगः पाठने अन्यत्र च संस्कृतभारत्याः कार्ये सहयोगः इति अस्ति इत्युक्ते अस्मिन् स्तरे यदा भवन्तः भवन्ति तर्हि संस्कृतभारत्याः कार्यविषये किञ्चित् साहाय्यं करणीयं तदपि अनिवार्यं सो कदाचित् पाठने सो तदर्थमेव भवन्तः यत्र सन्ति तत्र संस्कृतकेन्द्रमस्ति चेत् तत्र गत्वा साहाय्यं भवतां समीपे भवन्तः यत्र सन्ति तत्र संस्कृतकेन्द्रं नास्ति तर्हि अन्यमार्गेण अपि कार्यं तत्र कार्यसहयोगः दातव्यः एव किमर्थम् इत्युक्ते तत्र वयम् अत्र आगच्छामः पठामः इत्यादिकं सम्यक् उत्तमं परन्तु यदा कार्ये स्वं योजयामः तेन किं भवति अन्य कार्यकर्तारः अपि सन्ति किल तैः सह अस्माकं मैत्रीवर्धनं सम्पर्कः मैत्रीवर्धनम् इत्यादिकं भवति न केवलं तद् ते सर्वे संस्कृतेन वदन्ति यदा मेलनं भवति इत्यादिकं तेन अस्माकं संस्कृतज्ञानम् इतोपि वर्धते तत्र केवलं वयमेव एकत्र भूत्वा अस्तु वर्गम् आगच्छामि गृहपाठः समापयामि तथैव कुर्मश्चेत् सत्यं ज्ञानं वर्धते परन्तु यदा वयं कार्ये भवामः तदा अन्यैः सह सम्पर्कः मेलनम् इत्यादिकं भवति तेन अस्माकं संस्कृतज्ञानम् इतोपि सम्यक् वर्धते न केवलं तद् कदाचित् नूतनान् उपायान् वयं प्राप्तुं शक्नुमः ततः पठने कार्ये अनन्तरम् इत्यादिकं तत्र सो तदर्थमेव अत्र अपेक्षा वर्तते भवन्तः सर्वे तत्र कार्यसहयोगं ददतु इति सो अधुना तु यथा गतवर्षे भवत्सु अनेके अत्र ये सन्ति भवन्तः स्मरामि समाजनिधि अभियानम् इति आसीत् तत्र
भवन्तः जनानां सम्पर्कं कृतवन्तः दूरवाण्या अथवा दूरवाण्या आह्वानं कदाचित् केचन तदपि कृतवन्तः, अन्ये केचन तत्र वाट्साप् माध्यमेन सन्देशान् प्रेषितवन्तः। स्मरन्ति वा भवन्तः? So, इदानीं सः समयः पुनः आगतः अस्ति। प्रायः एतस्मात् सप्ताहात् आरभ्य वयं जनानां सम्पर्कं कुर्मः। जनाः इत्युक्ते ये संस्कृतभारत्याः विषये किमपि न जानन्ति तथा न, भवन्तः जानन्ति एव, वयं तस्मिन् विषये पूर्वमेव सम्भाषणं कृतवन्तः। एते सर्वे अस्मत्सदृशाः एव, इत्युक्ते संस्कृतभारत्याः सम्पर्के सन्ति, पूर्वं समाजनिधि समर्पणं कृतवन्तः, तेषामेव सम्पर्कं कुर्मः। इट् इस् बेसिकली almost like preaching to the choir इव भवति। सो तेषां सम्पर्कं कुर्मश्चेत् ते अपि सन्तुष्टाः भवन्ति स्मरणार्थं। ये जनाः मम किञ्चित् सङ्कोचः वर्तते दूरवाणी कर्तुं, तर्हि वाट्साप् मेसेज् प्रेषयतु, चिन्ता नास्ति तत्र। सो तथा भवन्तः सर्वे अत्र ये सन्ति भवतां सम्पर्कम् अहं करोमि अनन्तरं। सो कृपया भवन्तः अपि तत्र साहाय्यं कुर्वन्तु। सः एकः उपायः कार्यार्थं, तथा अनेके उपायाः सन्ति। उदाहरणम् इदानीं तत्र संस्कृतभारत्याः भिन्नानि कार्याणि भवन्ति, भिन्न कार्यविभागाः सन्ति राष्ट्रीयस्तरे। तेषामपि बहु साहाय्यम् अपेक्षितम्। उदाहरणम् अत्र न जानामि, भवत्सु उदाहरणं कश्चित् जनः तत्र वेब्सैट् इत्यादि विषयेषु तस्य आसक्तिः अथवा तत्र किं वदामः, सः निष्णातः इति चिन्तयामः, सः जनः तत्र वेब्सैट् तत्र रिजिस्ट्रेशन् पेज् पुटिङ्ग् टुगेदर् तादृशकार्यं यद् भवति अथवा कंटेंट इत्यादिकं तत् कर्तुं शक्नोति। अथवा कंटेंट विषये उदाहरणं भवत्सु कश्चित् जनः तत्र प्रूफ् रीडिङ्ग् एडिटिङ्ग् कर्तुं शक्नोति, इत्युक्ते आङ्ग्लभाषया तत्र लेखने समर्थः इति भवन्तः चिन्तयन्ति, सः जनः कंटेंट अस्ति, कदाचित् कंटेंट तत्र दोषाः स्युः, तेषां निवारणम् इत्यादिकं कर्तुं तद्भवति तथा। सो एवं भिन्नानि कार्याणि भवन्ति। तेषां कार्याणां तत्र तेषु कार्येषु सहयोगं भवन्तः ददति चेत्, तेषु कार्येषु सहयोगं ददति चेत् तेन किं भवति, इतोपि सम्यक् रीत्या संस्कृतभारत्याः संस्कृतकार्यं सम्यक् भवति। तेन भवतां कृते अपि आनन्दः भवति। अनन्तरं तेन संस्कृतभारत इत्युक्ते अनेके नूतनाः आगच्छन्ति किल, तेषामपि सौकर्याय भवति। इमेजिन्, इदानीं भवन्तः अत्र आगतवन्तः, रिजिस्ट्रेशन् कृतवन्तः किल, भवत्सदृशः कश्चित् जनः तद् रिजिस्ट्रेशन् पेज् सेटअप् कृतवान् तत्र। another person just like you, IT field with little bit interest, सः रिजिस्ट्रेशन् पेज् सेटअप् कृतवान्। भवन्तः तत्र गत्वा पञ्जीकृतवन्तः वर्गार्थम्, अत्र आगतवन्तः। सो ही हैज हेल्प्ड यू किल तत्र। तथैव भवन्तः अपि साहाय्यं कुर्वन्ति चेत् अन्ये तस्य फलम् अनुभवन्ति, तेन एव तत्र कार्यम् अग्रे गच्छति। तत्र भगवद्गीतायाम् अस्ति किल, तत्र परस्परं भावयन्तः इति, तथा। सो वयं संस्कृतकार्यम् अग्रे नेतुं शक्नुमः। सो एते त्रयः अंशाः अवशिष्टाः आसन्, वयं तान् अंशान् अथवा सूचितवन्तः। यथा अहम् उक्तवान् अस्मि, अहं सर्वेषां साहाय्यं तत्र पृच्छामि समाजनिधि अभियानविषये। सो कृपया भवन्तः सर्वे तत्र साहाय्यं कुर्वन्तु इति मम प्रार्थना। तर्हि वयम् अग्रे सरामः। तत्र सप्तमः पाठः, वयं प्रथमं पाठं पठामः, पठित्वा अनन्तरं तत्र मुख्य अंशः यः भवति तम् अंशं स्वीकृत्य अग्रे सरामः, अस्तु वा? सो तर्हि तद् पूर्वं तत्र एकक्षणम्, अत्र एतद्
संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् एकैकपदमपि निक्षिपाम तत्पथे प्रत्यूहकण्टकम् उत्खनाम तत्पथे लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् चिन्तितं व्रतमिदम् आचराम जीवने स्वीकृतं व्रतमिदं न त्यजाम जीवने परजनैरपि व्रतं कारयाम जीवने परजनैरपि व्रतं कारयाम जीवने संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृतेन चिन्तनं मानसोल्लासनं संस्कृतेन लेखनं सर्वकार्यसाधनम् संस्कृतेन भाषणं भरतवर्षभूषणम् संस्कृतेन भाषणं भरतवर्षभूषणम् संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृताय अर्पणम् संस्कृताय अर्पणम् कृतवन्तः किल? आम् आम् महोदय। सो तर्हि एतदेव गीतं पूर्वमपि अहं प्रेषितवान् आसम् तत्र इत्युक्ते लिरिक्स् इत्यादिकं आम् पुनः तद् प्रेषयामि भवतां कृते, तेन भवन्तः तद् कुत्र अस्ति इति ज्ञातुं शक्नुवन्ति। तो अस्मिन् सप्ताहे भवन्तः किञ्चित् इत्युक्ते प्रयत्नं कुर्वन्तु। अहं पूर्वमपि आडियो प्रेषितवान् आसम्, पुनः एकवारं तदपि प्रेषयामि। तद् भवन्तः दृष्ट्वा तदनुगुणं भवन्तः तद् अभ्यासं कर्तुं प्रयत्नं कुर्वन्तु। अस्तु, अग्रे सरामः। तर्हि सारणिकर महोदय, तत्र ओम श्री गणेशाय नमः। तत्र सप्तमः पाठः पाठस्य आरंभिक पंक्तिः पठतु। जहि शत्रुं महाबाहो विशेषण विशेष्य भावः एतां घटनाम् उच्चैः पठत अवगच्छत च बहुनां दुर्गुणां विजेता शिवराजः स्वकीयं बलं वर्धयति स्म। तस्य उग्रतेजसां दलपतीनां प्रकाशमानाः खड्गाः सर्वासु दिक्षु स्वातन्त्र्याय परिभ्रमन्ति स्म। सम्यक्। ज्योति भगिनी, अनन्तरम्।
म्यूट् मध्ये अस्ति भगिनि, ज्योति भगिनि भवती म्यूट् मध्ये अस्ति। क्षम्यतां। तस्य उग्रतेजसां दलपतीनां तदभवत् स्वामी भक्ताः स्वामिभक्ताः शिवराज सैनिकाः सूचितेषु दुर्गेषु व्याघ्रवत् आक्राम्यन्ति स्म। तेषां बलवृद्धिः प्रहारैः विधर्मीयाणां मनोबलं प्रतिक्षणं क्षीयते स्म। पुनः पठतु। तेषां बलवद्भिः प्रहारैः विधर्मीयाणां मनोबलं प्रतिक्षणं क्षीयते स्म। तथा तत्र शिवाजी महाराजः तस्य विषये अत्र कथा वर्तते। तत्र तु सः दुर्गाणि तत्र सन्ति किल। सो बहूनां दुर्गाणां विजेता शिवराजः। बहूनां बहूनाम् इति शैलश्री भगिनी का विभक्तिः? षष्ठी बहुवचन। षष्ठी बहुवचनं, तदर्थमेव दुर्गाणाम् इति विशेष्यं, तदर्थमेव बहूनाम् अपि षष्ठी बहुवचनं भवति। विशेषण विशेष्य भावः। तत्र दुर्गः इति तत्र दुर्गः एव स्यात् तत्र प्रायः। इदानीं न स्मरामि। दुर्गः एव इत्युक्ते पुल्लिङ्गशब्दः। तेन बहूनां बहवः इति यथा गुरवः तथा भवति। गुरूणां बहूनाम् इति भवति। दुर्गाणां विजेता शिवराजः। विजेता तत्र दिनेश महोदय, विजेता इति किम् अन्तम्? अन्तं किं शब्दस्य? कः शब्दः? अकारान्त पुल्लिङ्ग। तत्र विजेता इति अस्ति किल। अकारान्त पुल्लिङ्ग इत्युक्ते यथा शिवराजः, रामः तथा भवेत्, परन्तु तथा नास्ति। विजेता इति अस्ति। न जानामि। हिण्ट् ददामि। पिता, माता। ऋकारान्तः पुल्लिङ्गः विजेतृ शब्दः। विजेता, विजेतारौ, विजेतारः इति भवति। प्रथमा विभक्तौ एकवचने विजेता इति रूपम्। विजेता शिवराजः। स्वकीयं बलम् इति तत्र नपुंसकलिङ्ग शब्दः। अकारान्तः नपुंसकलिङ्गः बलशब्दः। बलम् इति तत्र द्वितीया विभक्तौ अस्ति। स्वकीयं तदर्थमेव स्वकीयम् इति भवति। स्वकीयं बलम्। अत्र यत् स्थूलाक्षरैः सूचितानि सन्ति पदानि, तत्र विशेषणविशेष्यभावः वर्तते इति अर्थः। बहूनां दुर्गाणां विजेता शिवराजः। स्वकीयं बलं तथा उग्रतेजसां दलपतीनां। दलपतीनाम् इति तत्र दलपतिः इति अस्ति किल। पतिः इति शब्दः। पतिशब्दः वयं एकं श्लोकं जानीमः किल। रामाय रामभद्राय रामचन्द्राय वेधसे नाथाय रघुनाथाय सीतायाः पतये नमः इति एकः श्लोकः। तं श्लोकं जानन्ति वा सर्वे? आम् आम्। तत्र तस्मिन् श्लोके श्लोकः तु अस्माकं पूर्वजैः तथा श्लोकः उक्तः।
वयमपि तद् अङ्गीकुर्मः। परन्तु पाणिनिव्याकरणानुसारं तत्र कश्चित् दोषः वर्तते तत्र श्लोके। कः दोषः? प्रथमं तु तत्र श्लोकस्य अर्थः तु बहु सुलभः। तत्र रामं भिन्नजनाः भिन्नप्रकारेण तत्र आह्वयन्ति स्म अथवा तस्य नाम उच्चारयन्ति स्म इति तत्र भवति। सः दशरथस्य कृते रामः इति राम राम इत्येव सः वदति स्म, दशरथः पिता। अनन्तरं रामः रामभद्रः इति कौसल्या तं वदति, तं तथा सम्बोधयति स्म, हे रामभद्र रामभद्र इति। अनन्तरं कैकेयी रामचन्द्र इत्येव तम् आह्वयति स्म, रामं। यदा रामः लघुशिशुः आसीत् तदा कौसल्यायाः अपेक्षया कैकेयी एव तं रामं पालयति स्म अधिकतया, भरतेन सह राममपि। तदर्थमेव रामचन्द्रः रामचन्द्रः इति तस्याः कृते, कैकेय्याः कृते। अनन्तरं वेधसे इति तत्र अनन्तरं तस्मिन् विषये वदामः। तद् वसिष्ठः गुरुः, सः तं वदति स्म तत्र। सः शब्दः कः इति अनन्तरं चिन्तयामः। अनन्तरं किम् अस्ति? रघुनाथः इति। तत्र अयोध्या जनाः, तेषां कृते तु सः रघुनाथः, रघूणां वंशः, तत्र सः एव प्रसिद्धः इति तस्मिन् अर्थे रघुनाथः सः आसीत्। सः नाथः कस्य कृते? कस्याः कृते? सीतायाः कृते। नाथ नाथ इति सः तं रामम् आह्वयति स्म। अनन्तरं भवति सीतायाः पतये नमः इति। तत्र विदेहस्य इत्युक्ते सीता यतः आगतवती तत्रत्य जनाः तेषां कृते तु सीता अस्ति, सीतायाः पतिः एषः इति ते वदन्ति स्म। सो एवं भिन्नजनाः रामं भिन्नप्रकारेण तत्र आह्वयन्ति स्म इति तत्र कश्चित् श्लोकः सूचयति। तत्र द्वित्राः अंशाः, मीन् सामान्य तथा भवति, परन्तु श्रीरामः, रामस्य नामस्मरणं तेन भवति, वयं श्लोकान् वदामः, बालानपि पाठयामः इत्यादिकं। तत् सम्यक्। तत्र द्वित्राः अंशाः। प्रथमः अंशः कः अस्ति? रामाय, तत्र कः शब्दः? पुल्लिङ्गः। रामशब्दः, अकारान्त रामशब्दः। रामभद्राय, चतुर्थी विभक्ति। चतुर्थी विभक्ति विषये न पृच्छामि, शब्दः कः? रामभद्रः। रामभद्रा इति पुनः रामवत् एव अकारान्त पुल्लिङ्गशब्दः। रामचन्द्राय, रामचन्द्र रामचन्द्र, तत्रापि अकार रामवत् एव। अनन्तरं रघुनाथाय, रघुनाथ, तत्रापि अकारान्त पुल्लिङ्गशब्दः। नाथाय, नाथ पुल्लिङ्गशब्दः, तत्रापि अकारान्त। तत्र एते सर्वे दशरथः, कौसल्या, कैकेयी, अनन्तरं अयोध्याजनाः, अनन्तरं सीता, एकरीत्या संस्कृतव्याकरणविषये सामान्याः, यथा वयं, मीन् ते सामान्याः न, यथा वयं भवामः तथा सामान्यजनाः ते। तदर्थमेव ते सर्वे अकारान्त पुल्लिङ्गशब्दं स्वीकृत्य तस्य आह्वानं कुर्वन्ति स्म। राम, रामः, रामभद्र, रामभद्रः, अनन्तरं रामचन्द्रः, रामचन्द्र, रघुनाथः, रघुनाथ, नाथः, नाथ, तथा अकारान्त पुल्लिङ्ग सुलभशब्दः किल, तदर्थं। परन्तु वसिष्ठः तथा नास्ति, सः तु गुरुः, सः सर्वं जानाति। तदर्थं सः वेधसे इति सकारान्त पुल्लिङ्गः वेधस् शब्दः, वेधाः इति भवन्ति।
तत्र चतुर्थी विभक्तौ वेधसे इति भवति। वेदाः इत्युक्ते सृष्टिकर्ता इत्यर्थे भवति तत्र। सो वेद सः तु गुरुः किल आचार्यः, सः तु ऐसा वैसा सामान्यजनः नास्ति। सो तदर्थमेव सः तु वेधसे इति। पश्यन्तु तत्र डिफरेन्स्। सामान्यजनाः किं तम् आह्वयन्ति स्म, ज्ञानी वसिष्ठः सः किं वदति स्म इति। केवलं हास्यार्थं वदामि, अन्यथा मा चिन्तयन्तु। सो तत्र वेधसे इति तद् एकः अंशः। द्वितीय अंशः अस्ति सीतायाः पतये नमः। अत्र पति इति शब्दः, इकारान्त पुल्लिङ्गः पतिशब्दः। पतिशब्दः हरिशब्दवत् न भवति। हरिशब्दं वयं जानीमः, इकारान्त पुल्लिङ्ग हरिशब्दः। वदन्तु रूपाणि। हरिः हरिं हरिः हरिणा हरि हरि अस्तु, एकवचने वदामः, एकवचने वदामः। हरिः हरिं हरिणा हरिणा हरये हरये हरिः हरिः हरौ हरेः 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 हरौ इति भवति। हरौ हे हरे इति संबोधने भवति। हरौ तदनन्तरं तत्र एतद् भवति। परन्तु तत्र पतिशब्द स्वीकुर्मश्चेत् पतिः एकवचने पतिः, पतिं द्विवचने अपि, तृतीया क्षम्यतां, प्रथमा विभक्तौ पतिः, द्वितीया विभक्तौ पतिं, तृतीया विभक्तौ पत्या इति भवति, न तु पतिना इति भवति। हरिणा अस्ति किल, तथा न भवति, पत्या इति भवति। अनन्तरं तत्र हरये इति चतुर्थी, अत्र तु पतये इति न भवति, पत्यै इति भवति। तत्र किञ्चित् भिन्नम्। अनन्तरं हरेः पतेः क्षम्यतां पत्युः इति भवति, क्षम्यतां पत्युः इति भवति। पत्युः पत्युः, पतेः इति न भवति, पत्युः पत्युः। अनन्तरं पत्याम् इति भवति, तत्र पतौ इति न भवति। इत्युक्ते तत्र यद्यपि इकारान्त शब्दः, तथापि तत्र भेदः वर्तते तत्र। परन्तु सः भेदः यदा पतिशब्दः समासे भवति, समासे इत्युक्ते सीतापतिः, तत्र समासः, तत्र सेनापतिः लक्ष्मीपतिः सेनापतिः तथा भवति चेत् तत्र हरिवत् भवति। इत्युक्ते एकरीत्या उदाहरणं सीतापतिः लक्ष्मीपतिः श्रीपतिः इत्यादि नामानि वयं स्वीकुर्मश्चेत्, इत्युक्ते काचित् महिला, इत्युक्ते महिला तत्र आवश्यकी, तदा एव पतिशब्दस्य हरिशब्दवत् भवति, नो चेत् न भवति। अवगच्छन्ति वा पन् मम? तत्र पतिशब्दस्य समासे एव हरिशब्दवत् भवति, न अन्यथा इति। अस्तु वा? दलपतिः यत्र दलस्य पतिः सः दलपतिः, अत्र तु हरिवत् भवति, दलपतीनाम् इति। दलपतिः दलपतिं दलपतिना दलपतये दलपतेः दलपतेः दलपतौ हे दलपते, तथा यथा हरिशब्दः तथा भवति। परन्तु केवलं पतिः इत्येव भवति, तत्र रूपाणि भिन्नानि। अवगतवन्तः? परन्तु अस्माकं श्लोकः रामाय रामभद्राय, तत्र तु सीतायाः पतये इति अस्ति। सीतायाः पतये, पतये इति पृथक् अस्ति। कथं? व्याकरणानुसारं नास्ति किल, तत्र अस्माभिः स्वीकरणीयमेव। किमर्थम्? अस्माकं पूर्वजाः तथा कृतवन्तः, उक्तवन्तः। पूर्वजाः तथा उक्तवन्तः इति कृत्वा तत्र तु साधु। परन्तु यदा वयं किमपि वाक्यं वदामः अथवा लिखामः, सीतायाः पतये नमः, अशुद्धं भवति। अस्तु वा? केवलं तस्य श्लोकस्य
विश्लेषणसमये श्लोकं यदा लिखामः तदा, परन्तु अन्यथा अन्यसमये उदाहरणं उदाहरणं शैलश्रियाः पत्याः इति न वदामः, पतेः इति न वदामः, तत् सम्यक् न भवति। पत्युः इत्येव वक्तव्यं, पत्युः नाम किमपि वक्तव्यम्। अस्तु, सो जयश्रीः अत्र अस्ति, जयश्रियाः पत्युः इत्येव वक्तव्यं। तत्र यथा पतिशब्दः भवति, समासः नास्ति, परन्तु जयश्री पतिः इति समासः भवति, तत्र हरिशब्दवत् भवति। अवगतवन्तः? सीता, तत्रापि अपरमपि अस्ति। इदानीं पश्यन्तु, तत्र अनुष्टुप् छन्दः तत्र भवति। रामाय रामभद्राय आहत्य तत्र 3 + 5 8 अक्षराणि सन्ति। अनन्तरं रामचन्द्राय वेधसे 5 + 3 तत्रापि 8 सन्ति। अनन्तरं तृतीयपादः रघुनाथाय नाथाय तत्रापि 5 3 8 सन्ति। सीतायाः पतये नमः, सीतापतये नमः भवति, तत्र किं भवति? 5 2 7 एव भवन्ति। तत्र छन्दः गच्छति। सीतायाः पतये तत्र 3 3 नमः 2 8 भवन्ति। सो तदर्थमेव अस्माकं पूर्वजाः प्रायः छन्दसः निमित्तं तत्र दोषं कृतवन्तः, परन्तु ते कृतवन्तः, अस्माभिः न करणीयम्। अस्तु वा? अस्तु, अग्रे सरामः। अवगतवन्तः वा व्याकरणांशां? तत्र पतिः, तत्र सूत्रमेव तथा अस्ति, पतिः समासे एव इति। इत्युक्ते पाणिनिसूत्रानुसारं पति शब्दः समासे एव हरिशब्दवत् भवति, न अन्यथा इति। पार्वती पतये समस्तपदमस्ति खलु? तद् पार्वतीपदे तद् हर हर महादेव तद् भिन्नं, तत्र तु समस्तपदं, तत्र तु दोषः एव नास्ति। केवलम् अस्मिन् श्लोके सीतायाः पतये तत्र दोषः वर्तते। प्रायः दोषः किमर्थं ते कृतवन्तः इत्युक्ते छन्दः सम्यक् भवतु इति प्रायः, परन्तु ते कृतवन्तः इट्स् अलोड्, वयं कुर्मः नाट् अलोड्। अस्तु, अग्रे सरामः। सो अत्र अनन्तरं किमस्ति? दलपतीनां उग्रतेजसाम् इति, तेजस् तत्र सकारान्तः दलपतिः इति, तत्र तु पुल्लिङ्गशब्दः, सकारान्तः पुल्लिङ्गः उग्रतेजस् शब्दः, तत्र तु उग्रतेजसाम् इति षष्ठी बहुवचने, दलपतीनाम् इति षष्ठी बहुवचने। प्रकाशमानाः खड्गाः, का विभक्तिः? का विभक्तिः? प्रथमा विभक्तिः बहुवचनं। प्रथमा विभक्तिः बहुवचनं। प्रथमा, किमर्थं प्रथमा? क्रियापदं किं? क्रियापदं किम् इति ज्ञातव्यं। क्रियापदमस्ति परिभ्रमन्ति इति अस्ति। परिभ्रमन्ति, के परिभ्रमन्ति? प्रकाशमानाः खड्गाः, खड्गाः परिभ्रमन्ति। कीदृशाः खड्गाः? प्रकाशमानाः खड्गाः परिभ्रमन्ति। केषां? दलपतीनां। कीदृशां दलपतीनां? उग्रतेजसां दलपतीनां। कुत्र? दिक्षु। पुनः कुत्र? सर्वासु दिक्षु। तत्र सर्वासु तत्र स्त्रीलिङ्गशब्दः। दिक्षु, दिक् शब्दः स्त्रीलिङ्गे भवति। अस्तु, तथैव यत्र यत्र अस्ति भवन्तः किञ्चित् पठन्तु। अस्तु वा? अवगच्छन्तु। इदानीं शरश्री भगिनी पठितवती। दिनेश भवान् पठतु शिवराजस्य। शिवराजस्य पदे पदे वर्धमानं सामर्थ्यं दमयितुं
आदिल शाहस्य सेनापतिः अफजल खानः प्रतिज्ञाम् अकरोत्। तदनन्तरम् एव सः महतीं सज्जताम् आरब्धवान्। न केवलं तावत् अपि तु शिवराजं कपटस्नेहन् मारयितुं निश्चयं कृतवान्। कपटस्नेहेन मारयितुं निश्चयं कृतवान्। जयश्री भगिनी, तत्र तु वर्धमानं सामर्थ्यं सामर्थ्यम् इति अस्ति। तत्र किं लिङ्गं दिनेश महोदय? नपुंसकलिङ्गं। का विभक्तिः? द्वितीया विभक्ति। द्वितीया विभक्ति। तत्र दमयितुम् इत्यमस्ति। किं दमयितुं? सामर्थ्यं दमयितुं। कः? सेनापतिः अफजल खानः प्रतिज्ञाम् अकरोत्। महतीं सज्जतां किं लिङ्गं तत्र? स्त्रीलिङ्गं। का विभक्तिः? द्वितीया विभक्ति। महतीं सज्जताम्। अस्तु, जयश्री भगिनी अग्रे। ततः अफजल खानः निश्चिन्तेन मनसा शिवराजम् आक्रान्तुं तुलजापुरं प्रति प्रस्थितः। निबिडं जावलीवनं ससैन्यं प्रविश्य पर्वतमूषिकस्य शिवराजस्य ग्रहणं तु दुष्करमेव। तर्हि का गतिः? सन्धेः व्याजेन शिवराजस्य आह्वानं करणीयम्। तेन अग्रिमं कार्यं सुकरं भवेत् इति खानः चिन्तितवान्। सः दूतमुखेन शिवराजेन मेलितुम् इच्छां प्रदर्शितवान्। तत्र अफजल खानः आगच्छति। सः तु इदानीं कपटस्नेहेन शिवाजी महाराजं मारयितुम् इच्छति। मनसा सः तथा चिन्तितवान् अस्ति। अनन्तरं शिवराजं तथा आक्रान्तुं तुळजापुरम् इति तत्र आगतवान्। तत् प्रति प्रस्थितः। प्रतीति अहं गतसप्ताहे उक्तवान् किल, प्रस्थितः, तुळजापुरं प्रति प्रस्थितः। तुळजापुरः अस्ति, तं प्रति सः गतवान् इति। प्रति इति तत्र भवति। अत्र तु उपसर्गः नास्ति, नामपद अव्ययं भवति अत्र। तेन तस्य प्रयोगः भवति। तुळजापुरं प्रति प्रस्थितः। निबिडं जावलीवनं। निबिडं नाम तत्र गहनम् इति तस्मिन् अर्थे। गहनम् अरण्यं तद् जावलीवनं। तत्र गत्वा शिवराजेन सह तत्र युद्धं नाम दुष्करमेव। तदर्थमेव सः सन्धिव्याजेन शिवाजी महाराजम् आहूय तं कपटेन मारयितुम् इष्टवान् अस्ति। पश्यामः किमिति। देवशेष, राजनीतिज्ञः। राजनीतिज्ञः शिवराजः अपि वयोवृद्धं ज्ञानवर्धं गोपीनाथ वर्यं राजदूतरूपेण खानं प्रति प्रेषितवान्। पुनः पठतु। राजनीतिज्ञः शिवराजः अपि वयोवृद्धं ज्ञानवर्धं ज्ञानवृद्धं गोपीनाथवर्यं राजदूतरूपेण खानं प्रति प्रेषितवान्। वयोवृद्धः, वयसा वृद्धः, वयोवृद्धः, ज्ञानेन वृद्धः, ज्ञानवृद्धः। कदाचित् भवति किल, अस्माकं तत्र कदाचित् केचन बालाः अल्पे वयसि एव बहु विषयान् ते जानन्ति अथवा कर्तुं शक्नुवन्ति इत्यादिकं, तत्र विचारान् मण्डयन्ति इत्यादिकं। यथा विवेकानन्दः, शङ्कराचार्यः इत्यादयः आसन् तादृशाः। ते तु
वयसा वृद्धाः न, ज्ञानेन वृद्धाः ते, ज्ञानवृद्धाः इति वदामः। तो एषः गोपीनाथवर्यः न केवलं वयसा परन्तु ज्ञानेनापि वृद्धः, इत्युक्ते ज्ञानी आसीत् सः। तम् एषः राजदूतरूपेण प्रेषितवान्, पुनः खानं प्रति प्रेषितवान् इति। वसन्तः। सः गत्वा निवेदितवान्। सः गत्वा निवेदितवान्, खानवर्य, भवान् अस्मदीयं महाराजं सन्ध्यर्थम् आहूतवान् इति परमा दयालुता। भवतः पराक्रमः अग्नितुल्यः। तेनैव अखिलस्य भूमण्डलस्य शोभा वर्धिता अस्ति। किन्तु अत्र आगन्तुं तस्य महत् भयं वर्तते। अतः भवान् एव जावळी प्रदेशं समागत्य महाराजाय अभयं दातुम् अर्हति। दूतस्य तथाविधं कातरं वचनं श्रुत्वा खानः जावळी प्रदेशे मेलनम् अंगीकृतवान्। ससैन्यं प्रस्थितः सः प्रतापदुर्गात् किञ्चित् दूरे शिबिरं स्थापितवान्। शिवखानयोः मेलनस्थानं शिबिरात् दूरे उत्तुङ्गस्य दुर्गस्य अधः एकस्मिन् पटगृहे निश्चितम्। एतां कथां तु वयं जानीमः एव। एषः वदति शिवाजी महाराजः मम समीपम् आगच्छतु इति। कः? अफजल खानः। परन्तु शिवाजी महाराजः अनन्तरं तस्य मन्त्रिणः सर्वे समालोचनं कुर्वन्ति। ते वदन्ति तत्र न गच्छामः, कथञ्चित् तम् अत्र आह्वयामः। परन्तु कथं? तदर्थमेव वयं वदामः वयं भयभीताः। भवान् तु एवं, तदर्थमेव तत्र तदस्ति। भवान् अस्मदीय महाराजं सामर्थ्यम् एवं सन्ध्यर्थम् आहूतवान् इति। भवतः परमदयालुता, भवतः पराक्रमः अग्नितुल्यः। अग्नितुल्यः, अग्निः कदाचित् प्रविशति चेत् सर्वं नाशं करोति, तथा भवान् इति तम् उपरि नयति सः। अनन्तरं अखिलस्य भूमण्डलस्य शोभा वर्धिता अस्ति। तेन एव भवान् अग्नितुल्यः अस्ति, भवतः सामर्थ्यम् एवम् अस्ति इत्यादिकम् उक्त्वा तम् उपरि उपरि नीत्वा सः यथा अङ्गीकरोति जावळीवनम् आगन्तुं तथा कारयति। कः? गोपीनाथवर्यः। एषः अपि अङ्गीकरोति, अस्तु आगच्छामि इति। विमला भगिनी, तत्र एकस्मिन् पटगृहे, पटगृहं नाम यथा वयम् अस्माकं भवति किल, तत्र शिबिरेषु तत्र वस्त्रेण निर्मितं किञ्चित् स्थानं भवति, यत्र आतपः अथवा इत्यादिकम् आगच्छति चेत् तस्य अधः भवितुं शक्नुवन्ति। अनन्तरं रात्रिवासः अपि करणीयः किल, तदर्थमेव तत्र टेण्ट् इति वयं यत् वदामः तदेव पटगृहं। कोऽपि प्रश्नः कस्यापि? महोदय, तथाविधं किं? तथा भवानेव वदतु। तथा इत्युक्ते किं? भवान् जानाति किल, तथा इति जानाति? जानाति वा न जानाति वा? तथा इति जानाति। हाँ, विध द्विविधम्। उदाहरणम्, अत्र अनेके विधाः जनाः सन्ति, अनेके विधाः। तथा विधम् इत्युक्ते तथा यथा अङ्गीकृतं, यथा दूतस्य इत्युक्ते गोपीनाथवर्येण यदुक्तं तदनुगुणम् इति अर्थः। तथा विधम्। सः किम् उक्तवान्? सः तु भयभीतः, अस्माकं महाराजः शिवाजी, भवानेव आगच्छतु इति। आमाम् आगच्छामि इति। तथा अवगतं? तथा विधम्। विमला भगिनी, रात्रिः रात्रिः अतीता, सूर्योदयः जातः। भवानी भक्तः शिवराजः लौहमयं दृढं कवचं
दीक्ष्णानि व्याघ्रणकानि रक्तं शिरस्त्राणं दीक्षणं कृपाणं च धृत्वा अपजलेन मेलितुं प्रस्थितः। पुनः पठतु, पुनः पठतु, मन्दं पठतु। तीक्ष्णं कृपाणं च रात्रिः, ततः पठतु। रात्रिः अतीता, रात्रिः अतीता, अनन्तरं रात्रिः अतीता, सूर्योदयः जातः, भवानी भक्तः शिवराजः लौहमयं दृढं लोहमयं वदतु, लोहमयं दृढं कवचं, दृढं महाप्राण, अल्पप्राण महाप्राण, दृढं चतुर्थे स्तरे सन्ति, तत्र दोषः न करणीयः। दृढं भवानी भक्तः, भवानी भक्तः शिवराजः लोहमयं दृढं कवचं, दृढं कवचं तीक्ष्णानि तकारः तीक्ष्णानि व्याघ्रनखानि नखानि। भवती तमिळ् भाषी वा? भवती तमिळ् भाषी वा? आं महोदय। अस्तु तर्हि चिन्ता नास्ति। नख, नखमिति वदामः किल, शूर्पणखा, नखा, व्याघ्रनखानि रक्तं शिरस्त्राणं दीक्ष्णं तकारः तीक्ष्णं कृपाणं च धृत्वा अपजलेन मेलितुं अफ्जलनेन मेलितुं प्रस्थितः। सम्यक्। चक्रमहोदय। तत्र लौहयम् इति मुद्रणदोषं वा? लोहमयं, लौ इति अस्ति वा? लौहमयं क्षम्यताम्, अहमपि न दृष्टवान्। लोहमयम् अपजलेन अफ्जल खान अस्ति किल, अफ्जलेन इति, अफ्जलेन तत्र किम् अस्ति भवतां पुस्तके? अफजलेन अत्र हलन्त नास्ति, अफजलेन हलन्त नास्ति। सत्यं, तत्र चिन्ता नास्ति। अफजलेन अफजलेन इति वक्तव्यं, यथा भगिनी उक्तवती, सम्यक् एव, परन्तु तस्य नाम तु अफजल इति भवति किल, अफजल खान इति, तदर्थमेव तथैव वदामः। अफजल खानेन मेलितुं प्रस्थितः। अस्तु, सबिहा भगिनी, चक्रमहोदय, मम क्रमः। आगतं शिवराजं दृष्ट्वा अप्चलः प्रसन्नः अभवत्। सः स्वस्थानात् सहसा उत्थितः। एषः शिवराजः अबुधः अस्ति इति चिन्तयन् सः तं विविधानि मधुराणि वचनानि उक्तवान्। विविधानि मधुराणि वचनानि उक्तवान्। धीरः शिवराजः अपि तस्य छलयुक्त वचनानि अवगतवान्। सम्यक्। सो एषः आगच्छति, एतं दृष्ट्वा अफ्जलखानः चिन्त्यते, अभवत्, अद्य
एतं मारयामि अहम् इति चिन्तयति। अनन्तरं तत्र कपटयुक्त न कपटः किल सः, तदर्थमेव सः विविधानि मधुराणि वचनानि अपि वदति। परन्तु शिवाजी महाराजः जानाति एषः कीदृशः इति, धूर्तः किल। सो धूर्तस्य वचनं यत् किमपि मधुरं स्यात् तथापि पृष्ठतः अन्यत् किमपि भवति, तद् जानाति शिवाजी। अस्तु सभ्य भगिनी, धीरः शिवराजः। धीरः शिवराजः अपि तस्य छलयुक्तवचनानि अवगतवान्। अपजलः समक्षं स्थितं शिवराजम् आलिङ्गतुं दीर्घौ हस्तौ प्रसारितवान्। अपजलः स्थूलः उन्नतः च राक्षसदेहस्य अपजलस्य पुरतः शिवराजः वामनः दृश्यते स्म। घोरमुखः खानः सुदर्शनं शिवराजं झटिति आलिङ्गितवान्। तत्र किमस्ति, शिवराजः आगच्छति, अनन्तरं अप्सरः किं करोति, समक्षं, तस्य पुरतः एव अस्ति, समक्षं स्थितं शिवराजं, शिवराजः तत्र स्थितं शिवराजम् आलिङ्गितुं सः दीर्घौ हस्तौ प्रसारितवान्। सः यदा कदापि तत्र धूर्तः तथा झटिति करोति चेत् तत्र किमपि अस्ति इत्येव चिन्तनीयं। शिवराजः जानाति तद्। सो राक्षसदेहस्य अफ्जलस्य पुरतः शिवराजः वामनः दृश्यते स्म। सः तु उन्नतः, स्थूलः अपि। तर्हि कृष्णमहोदय, घोरमुखः खानः। घोरमुखः खानः सुदर्शनं शिवराजं झटिति आलिङ्गितवान्। शिवराजस्य शिरः अफ्जलस्य विशालं उरः अस्पृशत्। अग्रे। दृष्टाशयः खानः सपदि शत्रुकर्षणं शिवराजं कण्ठे गृहीत्वा गुप्तरूपेण स्थापितया छुरिकया घातयितुं विफलं प्रयत्नं कृतवान्। तो तत्र अफ्जल खानः किं करोति, यदा आलिङ्गनं भवति, सः तु वामनः, प्रायः अत्र उरसः भागे भवति। तदा तु एषः चिन्तयति, एवं तस्य समीपे चुरिका अस्ति, शिवराजस्य कण्ठः तु अत्र अस्ति, एवं करोमि इति चिन्तयति। कः? अफ्जलः। परन्तु शिवराजः तत् सम्यक् जानाति, अवगच्छति तद्। अनन्तरं सः किं करोति पश्यामः। दुष्टाशयः, दुष्टः आशयः यस्य सः भवति दुष्टाशयः। यस्य आशयः दुष्टः अस्ति सः भवति दुष्टाशयः। इत्युक्ते खानः। सुदर्शनः शिवराजः, यस्य दर्शनं शोभितं सुशोभनं भवति, शोभनं भवति, सः सुदर्शनः इति द्रष्टुं पश्यामश्चेत् मनसि आनन्दः भवति, सः भवति सुदर्शनः। सारणिकर महोदय पुनः तत्र किमस्ति, दुष्टाशयखानः सपदि
शत्रुकर्षणं शिवराजं कण्ठे गृहीत्वा तत् कर्तुम् इच्छति। शिवराजस्य तस्य प्रयत्नः तु विफलः जातः, सः तथा कर्तुं न शक्तवान्। किमर्थं पश्यामः इदानीं। सार्णिकर्जी, शिवराजस्य कवचं म्यूट् मध्ये अस्ति महोदय। शिवराजस्य केवलं कवचं छिन्नः जातं। विद्युद्वेगः शिवराजः अपि स्वकीयेन दीर्घेण कृपाणेन खानस्य उदरं विदारितवान्। सो सः तु शिवाजी एवमेव नागतवान् आसीत्। सः हस्ते व्याघ्रनखान् धृत्वा एव आगतवान् आसीत् तत्र। किमर्थमित्युक्ते तावान् समयः न भवति किल। एषः किं करोति, अफजल् खानः आलिङ्गनम् अनन्तरं समीपे एव तत्र छुरिका भवति, स्वीकृत्य एवं सर्वं प्रायः वितिन् 5 seconds तत्र। सो तस्मिन् समये नखान् धृत्वा तद् समयः नास्ति, समयः अपि नास्ति, तत्र अवकाशः अपि न भवति। तत्र किमर्थमित्युक्ते एषः तु आलिङ्गति किल। तदर्थमेव एषः धृत्वा एव आगतवान् आसीत्। अनन्तरं तत्र स्थानमपि तथा आसीत्। एषः वामनः, सः तु उन्नतः। अत्र उदरस्थाने एव तस्य एवं भवति स्म। सो गुड् पोसिशनिङ्ग् इति वदामः किल तत्र। भवन्तः NFL यदा पश्यन्ति, NFL मध्ये गुड् फील्ड् पोसिशन् इति वदन्ति, पण्टिङ्ग् अनन्तरं तथा। सो शिवाजी महाराजस्य कृते उत्तमस्थानं तत्र आसीत्। सः तत् स्वीकृत्य एवं कृतवान् इति। ज्योति भगिनी अग्रे। विद्युद्वेगः, यस्य वेगः विद्युत् इव अस्ति सः विद्युद्वेगः। ज्योति भगिनी। हतोऽहं वञ्चितो अहम् इति उच्चैः क्रन्दन् मूर्तिभञ्जकः खानः छिन्नः वृक्षः इव भूमौ पतितः। वृषं पीडितः गतप्रभः सः क्षणार्धेन मृतः। चिरप्रवृद्धं पापं शान्तम् अभवत्। तत्र सो हतोऽहं वञ्चितोऽहं तदेव वदन्ति। हमास् जनापि तदेव वदन्ति, वञ्चिताः वयं वञ्चिताः इति। आरम्भे ते एव गत्वा सहस्राधिकान् इस्रेल् जनान् मारितवन्तः। इदानीं ते वदन्ति वञ्चिताः वयम् इति तथा। सो अफजल् खान् अपि तथैव, तद् तेषां परम्परायामेव तथा अस्ति। यत् करणीयं तत् सर्वं कृत्वा विक्टिमैसेशन् तद् कार्ड् प्ले कुर्वन्ति सर्वत्र। सो अत्रापि एषः तदेव कृतवान्। कः? अफजल् खानः। क्रन्दन् क्रन्दति, कीदृशं पदं? शत्रन्तं रूपं, पुल्लिङ्गे शत्रन्तं रूपं। क्रन्दन् मूर्तिभञ्जकः, तत्र सः अनेकानि मन्दिराणि तत्र गत्वा मूर्तिभञ्जनं कृतवान् आसीत्। सः मूर्तिभञ्जकः इदानीं शिवाजी महाराजेन छिन्नः वृक्षः इति भूत्वा भूमौ पतितः। भूमिः इकारान्त स्त्रीलिङ्गशब्दः, भूमौ पतितः। भृशं बहुधा पीडितः सः गतप्रभः इत्युक्ते तस्य प्रभागता इत्युक्ते सः मृतः इत्येव। सः क्षणार्धेन मृतः। चिरप्रवृद्धं पापं, बहुकालतः यद् पापं सः कृतवान् आसीत् किल, तद् शान्तम् अभवत्, सः गतवान् इति अर्थः। अस्तु, सो तत्र एकं सुभाषितरूपेण अस्ति। शैलश्री भगिनी भवती पठति वा? तत्र नैकदुर्गविजेतारं तत्र अस्ति वा? आम् आम् महोदय। किमस्ति?
पठतु। नैकदुर्गविजेतारं धर्मकण्टकनाशकं वन्देऽहं शिवराजं तं खानोदरविदारकम् इति अस्ति। नैकदुर्गविजेतारम् इति एकमेव पदम्। अनेकानि दुर्गाणि सः तत्र प्राप्तवान् आसीत्, जयं प्राप्तवान् आसीत्, विजेता आसीत् तत्र। तादृशं धर्मकण्टकनाशकं, सो तत्र अफजल् खानः, औरङ्गजेबः इत्यादयः धर्मकण्टकाः आसन्, तेषां नाशनं कृतवान् एषः शिवाजी महाराजः। वन्देऽहम्, अहं वन्दे तं शिवराजं खानोदरविदारकं। खान, अफजल् खानः यः अस्ति तस्य उदरस्य विदारणं कृतवान् सः। यथा पूर्वं नरसिंहः हिरण्यकशिपोः विदारणं कृतवान्, तथा एषः कृतवान् आसीत्। तथा एवं खानोदरविदारकं नैकदुर्गविजेतारं धर्मकण्टकनाशकं वन्देऽहं शिवराजं तं खानोदरविदारकम् इति श्लोकः। कृपया कण्ठस्थीकुर्वन्तु। भवतां बालाः सन्ति चेत्, इत्युक्ते भवतां बालाः अथवा भवतां पौत्रादयः सन्ति चेत् तान् भवन्तः पाठयन्तु एतं श्लोकं। Very important at this moment in the where we are, it is still the same everywhere. भवन्तः प्रायः न जानन्ति, बिहार मध्ये भवन्तः श्रुतवन्तः वा तां वार्तां? बिहार मध्ये तत्र खान सदृशः अपि धूर्तः इदानीम् अस्ति किल, इत्युक्ते सः तु भिन्नप्रकारेण धूर्तः। नीतीश वा तस्य मुख्यमन्त्री तत्र, सः हिन्दू तत्र विरामदिनानि यानि भवन्ति स्म पूर्वं शालायां, तानि विरामदिनानि निष्कास्य मोहरं, रमजान्, बक्रीद् इत्यादीनां कृते पूर्वं तु एकदिनम् इति आसीत्, 3 days इति कृतवन्तः सन्ति तत्र। सो श्रीरामनवमी तत्र शाला विरामदिनं पूर्वम् आसीत्, अधुना नास्ति। तद् स्थाने मोहरम् एकं दिनम् इति आसीत्, दिनत्रयम् इदानीं तथा कृतवन्तः सन्ति। इत्युक्ते एतादृश धर्मकण्टकाः न केवलं शिवाजी महाराजस्य काले, न केवलं हिरण्यकशिपुः तथा नरसिंहस्य काले, अधुना अपि सन्ति धर्मकण्टकाः। अस्तु, तर्हि कृपया भवन्तः पुनः पठन्तु। एतद् बहु आवश्यकम्। इदानीम् अहं दृष्टवान् सम्यक् एव पठन्ति, परन्तु इतोपि तत्र किं वदामः, दृढता आवश्यकी पठने। तत्र सम्भाषणमपि आवश्यकं, पठनमपि। तदर्थमेव भवन्तः कदापि एवं न पठन्तु। उदाहरणं, पुस्तकं स्वीकृत्य तथा मा पठन्तु। कथं पठन्तु? बहूनां दुर्गाणां विजेता शिवराजः स्वकीयं बलं वर्धयति स्म। तस्य उग्रतेजसां दलपतीनां प्रकाशमानाः खड्गाः सर्वासु दिक्षु स्वातन्त्र्याय परिभ्रमन्ति स्म। उच्चैः पठन्तु, अस्तु वा? भवन्तः उच्चैः पठन्ति, भवतामपि सम्यक् रीत्या कुत्रचित् दोषः भवति, अवगच्छन्ति इत्यादिकम्। अनन्तरम् आरम्भे किं कुर्वन्तु भवन्तः, यदा भवन्तः उच्चैः पठन्ति, पाठं वा अभ्यासं वा, तत्र रेकार्डिङ्ग् कुर्वन्तु। तन् रेकार्डिङ्ग् भवन्तः पुनः शृण्वन्तु, तेन भवन्तः अवगच्छन्ति कुत्र दोषः कृतः इत्यादिकम्, अस्तु वा? तेन एव तद् भवति। दोषरहितं पठनं यथा भवति तथा, अस्तु वा? कदाचित् किं करोमि, मम गृहे मम पतिः पत्नी अस्ति, पुत्रः अस्ति, पुत्री अस्ति, अथवा अन्य कोऽपि शुनकः अस्ति, मार्जालः अस्ति, उच्चैः पठामि चेत् चिन्ता न करणीया। तेन भवतां कृते इतोपि पुण्यं भवति। प्रथमं भवन्तः संस्कृतं पठन्ति चेत् भवतां पुण्यं, भवन्तः उच्चैः पठन्ति, ते शृण्वन्ति, तेषां पुण्यं भवति किल, तेन भवतां पुण्यं वर्धते।
सो तदर्थमेव संस्कृतम् उच्चैः पठन्तु वा तर्हि कृपया तत्र अभ्यासः अस्ति अभ्यासः यत् पाठस्य मुख्य अंशः इत्युक्ते विशेषणविशेष्यभावः तदेव अस्ति कृपया पठन्तु तद् सुलभमेव अस्ति वयं पूर्वमपि पठितवन्तः तद् भवन्तः तत्र किञ्चित् दीर्घः एव अस्ति तत्र एषः पाठः सो तर्हि सो अन्ते काचित् कथा वर्तते कथायां रिक्तस्थानं भवतां तत्र किम् अस्ति अन्ते किम् अस्ति कथा अस्ति वा तत्र काचित् end of the lesson end of this particular lesson तत्र अन्तिमपुटे किम् अस्ति कथा अस्ति वा कथा अस्ति महोदय मञ्जूषायाः उचितानि तद् अस्ति वा आम् आम् महोदय तत्र प्रथमं वाक्यं अन्ते लौकिककन्यायाः अस्ति अन्तिमपुटे लौकिककन्यायाः अस्ति लौकिक न्यायः वा कन्यायाः विशेषः अस्तु अस्तु प्रथमवाक्यं किं तत्र कथायाः प्रस्तुतं कमपि विषयं स्पष्टीकर्तुं संस्कृतसाहित्ये लौकिकन्यायां प्रयोगः क्रियते एतादृशाः शताधिकाः न्यायाः शास्त्रेषु काव्येषु च तत्र प्रयुक्ताः दृश्यन्ते एतद् भवतां पुस्तके एव अस्ति किल मम समीपे मञ्जूषायाः उचितानि अस्ति महोदय प्रथमवाक्ये कश्चन निष्ठुरः शैलश्री भगिनी किं पठितवती न भवती विच पेज पेज नंबर 48 I think Gita Sopanam मह्यमपि different अस्ति महोदय इदानीं भवतां सर्वेषां समीपे गीता सोपानस्य द्वितीयभागः अस्ति वा अथवा किम् आम् द्वितीयभागः अस्तु सो तत्र भवती यत् वदति तत् प्रायः एडिशन् डिफ्रेण्ट् वा तर्हि शैलश्री भगिनी भवत्याः एडिशन् किम् अस्ति तत्र कवर् पेज् अस्ति किल तदनन्तरं भवति एवं सेप्टेम्बर् 2019 मह्यं अक्टोबर् 2019 द्वितीयमुद्रणम् अस्तु तत्र किम् अस्ति भवान् वदतु चक्र महोदय भवतः 48 पेज् 48 कन्यायाः लौकिकन्याय अस्ति वा अस्तु तो तर्हि किञ्चित् भिन्नं स्यात् पूर्वतन एडिशन् मध्ये नूतन चिन्ता नास्ति यदस्ति तदेव पठन्तु अत्र तु मम भाषाप्रवेशपुस्तके तु कथा काचित् कथा अस्ति रिक्तस्थानानि भवन्ति अन्ते तत्र सुभाषितवत् अथवा श्लोकवत् किञ्चित् अस्ति तदपि अस्ति अत्र महोदय तथापि अस्ति अस्तु अस्तु कश्चन व्याधः तदेव तदेव कश्चन निष्ठुरः व्याधः अस्तु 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 प्रायः किञ्चित् एक्स्ट्रा तत्र योजितवन्तः सन्ति अस्तु भवन्तः कथां पठन्तु रिक्तस्थानानि पूरयन्तु इत्युक्ते तावत्पर्यन्तम् इत्युक्ते मध्ये अपि अनेके अभ्यासाः सन्ति तान् अभ्यासान् समाप्य कथामपि पठित्वा यथा योग्यं तत्र कृत्वा तत्र अन्ते शत्रावचितं कार्यम् आतिथ्यं गृहमागते छेत्तुः पार्श्वगतां छायां नोपसंहरते द्रुमः इति अस्ति कश्चित् श्लोकः तदपि पठित्वा तदनन्तरं सूक्तिः अपि भवति शठे शाठ्यं समाचरेत् इति
वेरी इंपॉर्टेंट। छठे शाठ्यं समाचरेत्। कश्चित् धूर्तः भवति, सो यदा धूर्तः भवति, यदा धूर्तः आगत्य एवं करोति तदा ओ अत्रापि करोतु इति न वक्तव्यम्। एषः अत्र करोति चेत् एवम् एवं करणीयं तस्य। षठे शाठ्यं समाचरेत्, तदेव अस्माकं चिन्तनम्। अस्तु वा? हा, तर्हि अत्र मङ्गलश्लोकम् उक्त्वा समापयामः। किञ्चित् विलम्बः अपि जातः वर्गे। तत्र अहमेव मङ्गलश्लोकं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। तर्हि वयम् एकं चित्रं स्वीकुर्मः, अनन्तरं विरमामः।